हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। उपस्थिताः समेपि श्रोतारः विद्वांसः आचार्याः, अद्याहं पुनः वाक्पदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां पुरतः उपस्थितोऽस्मि। अद्य उच्चरणपरतन्त्रत्वात् गुणः कार्यैः न युज्यते तस्मात् तदर्थैः कार्याणां सम्बन्धः परिकल्प्यते इति पद्यस्य कारिकायाः वा व्याख्यानं कर्तव्यमस्ति। तत्राहं किञ्चित् वच्मि। अन्वयः वर्तते उच्चरणपरतन्त्रत्वात् गुणः कार्यैः न युज्यते तस्मात् तदर्थैः कार्याणां सम्बन्धः परिकल्प्यते। इदं तु सत्यं यद् लोके अर्थबोधनाय एव शब्दः प्रयुज्यते। अर्थबोधनाय एव लोके शब्दः प्रयुज्यमानः भवति। एवं सति शब्दः अर्थाधीनः उच्चरणपरतन्त्रत्वात्। उच्चरण अर्थात अर्थबोधनाय एव लोके शास्त्रे वा प्रयुज्यमानः यः शब्दः सः शब्दः परतन्त्रत्वात् अर्थाधीनत्वात् गुणः बोधनीये अर्थे उपसर्जनीभूतः। अथ च अतः विधेयक्रियादिभिः न युज्यते न संबध्यते नियमः गुणानां परार्थत्वात् असंबन्धः समत्वाच्च इति। एवं सति उच्चारितस्य शब्दस्य स्वार्थे गुणीभूतत्वेन कार्यान्वयभावात् हेतोः उच्चारित शब्दस्य बोध्यैः अर्थैः लोके आनयनादिक्रियाणां परिकल्प्यते विधीयते इति कारिकायां समागताः ये शब्दाः तेषां शब्दानाम् अर्थः। इदानीं भर्तृहरिः किं प्रतिपादयितुमिच्छति, भर्तृहरिः अनेन पद्येन किं वक्तुं वाञ्छति इति एतद्विषये किञ्चित् वच्मि। यथा भवन्तः जानन्त्येव यद् लोके गामान इति वाक्ये शासनादिमान् पिण्डम् अर्थं बोधयितुं तद् उपायतया गवादि शब्दाः प्रयुज्यन्ते। कश्चनपि जनः गामान इति वाक्यं प्रयुज्यते, केनचिदपि जनेन यदि गामान इति वाक्यं प्रयुज्यते तदा तस्य प्रयुक्तस्य वाक्यस्य किं तात्पर्यम् अथवा सः वक्ता किमर्थं प्रयुङ्क्ते इदं वाक्यं। तर्हि वाक्यप्रयोगस्य कारणद्वयं भवति। एकञ्च कारणमस्ति यद् स्वाभिप्रायं परान् बोधयितुं लोके वाक्यप्रयोगः इति एकं कारणं। द्वितीयं कारणं भवति
यद संशय निवृत्त्यर्थमेव वाक्य प्रयोगः। यथा घटः नीलः अस्ति न वा अस्य संशयस्य निवृत्तिः घटः नीलघटः अस्ति इति वाक्ये नैव भवति। एवं सति वाक्यप्रयोगस्य तात्पर्यं द्विविधं। वाक्यप्रयोगस्य तात्पर्यद्वयम्। एकञ्च तात्पर्यं स्वाभिप्रायं परान् बोधयितुं शब्दप्रयोगः, अथ च संशय निवृत्त्यर्थमपि वाक्यप्रयोगः भवत्येव। यथा उक्तं यत् घटः नीलः अस्ति न वा, यदि एवं भूतः संशयः भवति चेत् तदा घटः नीलघटः अस्ति पूर्वोक्त संशयस्य निवृत्तिः घटः नीलघटः अस्ति इति वाक्ये नैव भवति। गामान इति वाक्यं यदुच्चरितं वर्तते तत्र कारणं शासनादिमान् पिण्डः यः अर्थः तदर्थबोधयितुं शासनादिमत पिण्डमर्थं बोधयितुमेव गवादि शब्दाः प्रयुज्यन्ते गामान इत्यादिषु वाक्येषु। अतः एतेन इदमेव आगच्छति यदि प्रयोगो नाम उच्चारणं शब्दस्य उच्चारणम् अर्थाधीनः एव। यमर्थम् एवं सति यदि अर्थाधीनः एव शब्द प्रयोगः तथा सति यमर्थं बोधयितुं शब्दः प्रयुज्यते सः अर्थः प्रधानः शब्दः तदुपायतया तदर्थं प्रति भवति अप्रधानः लोके। अर्थात लोके अर्थ विशेष्यक शब्द प्रकारकः एव बोधः। तथा सति शब्द प्रयोगस्य अर्थ परतंत्रत्वात् शब्द प्रयोगस्य अर्थाधीनत्वात् प्रधानीभूतः शब्दबोध्यः यः अर्थः तस्यैव अर्थस्य साधनतया क्रियासु अन्वयं लभते क्रियायाम् अन्वयो वा भवति। विशेष्यस्यैव एकः नियमः एकत्र विशेषणत्वेन अन्वितस्य गुणानांच परार्थत्वात् असंबन्धः असमत्वात् इति न्यायेन वा। तत्र एकत्र विशेषणत्वेन अन्वितस्य अपरत्र विशेषणतया अन्वयो न भवति इति सिद्धान्तरीत्या गामान इत्यस्मिन् वाक्ये गोपदबोध्यः यः अर्थः शासनादिमान् पिण्डरूपः तस्मिन् शासनादिमान् पिण्डरूपे अर्थे गोपदस्य विशेषणत्वात् गोपदस्य परतंत्रत्वात् पुनः तस्यैव गोपदस्य आनयन क्रियायाम् अन्वयः न भवति सिद्धांत विरोधात् न्याय विरोधात्। यतोहि शासनादिमान् पिण्डरूपार्थं प्रति यदा गोशब्दः परतंत्रः जातः गोशब्दः विशेषणीभूतः जातः पुनः विशेषणीभूतस्य गोशब्दस्य आनयन क्रियायाम् अन्वयः न भवतीति।
अतः गामान इत्यत्र अर्थस्यैव आनयनं शब्दस्य आनयनं न संभवति। अगनेर ढक इत्यादि सूत्रे अग्न्यादि शब्दाः अग्निशब्दः सूत्रस्थः यः अग्निशब्दः सः अग्निशब्दः लक्ष्यस्थः यः अग्निशब्दः तस्य अग्निशब्दस्य बोधकः। सूत्रस्थः यः अग्निशब्दः सः अग्निशब्दः लक्ष्यस्थः यः अग्निशब्दः तस्य बोधकः। अर्थात लक्ष्यस्थे अग्निशब्दे बोध्यत्वमस्ति, सूत्रस्थे अग्निशब्दे बोधकत्वमस्ति। बोध्यं प्रति बोधकस्य परतंत्र बोध्यं प्रति बोधकः परतंत्रो जातः, अर्थात विशेषणीभूतः अभवत। एवं सति यः सूत्रस्थः अग्निशब्दः विद्यते सः अग्निशब्दः लक्ष्यस्थः यः अग्निशब्दः तं प्रति विशेषणं जातम्। एवं सति विशेषणीभूतः यः शब्दः अग्निशब्दः सूत्रस्थः अग्निशब्दः तेन विशेषणीभूतेन शब्देन ढगादि प्रत्ययाः न भवन्ति इति। अथ च कार्य स्यात् एव कार्याणि भवन्ति, विशेषणात् कार्याणि न भवन्ति। इदमेव अस्याः कारिकायाः तात्पर्यं कल्पितं वर्तते। अस्याः कारिकायाः इदं तात्पर्यम् एवं सति सूत्रस्थः यः अग्निशब्दः तेन अग्निशब्देन न ढक् प्रत्ययः किन्तु लक्ष्यस्थः यः अग्निशब्दः तेन अग्निशब्देन ढक् प्रत्ययः इदं तात्पर्यम्। अत्र एकः प्रश्नः उपस्थितः भवति यद् विधिसूत्रे अर्थात अग्नेर्ढक् गोपयसोर्यत् इत्यादिषु सूत्रेषु उच्चरितः यः अग्निशब्दः गोशब्दो वा एकं शब्दमेव स्वीकरोमि, तो उच्चरितः यः अग्निशब्दः सः अग्निशब्दः लक्ष्यस्थ अग्निशब्दस्य बोधकः। अतः सूत्रस्थः अग्निशब्दः परतंत्रः जातः। सूत्रस्थ अग्निशब्दस्य लक्ष्यस्थ अग्निशब्द बोधकत्वात् परतंत्रः विशेषणीभूतः, परतंत्रः अर्थात विशेषणीभूतः। अतः सूत्रस्थ अग्निशब्दात् कार्यं न भवति, किन्तु लक्ष्यस्थः यः अग्निशब्दः सः अपि लौकिकार्थं प्रति परतंत्रः, लौकिकार्थं बोध्य सोपि परतंत्र। अग्नेर्ढक् इत्यस्मिन् सूत्रे यः अग्निशब्दः भवतु आग्नेयमिति लक्ष्यघटक अग्निशब्दस्य बोधकः बोधकत्वात् परतंत्रः, किन्तु लक्ष्यस्थः यः अग्निशब्दः सः अग्निशब्दः अपि यः लौकिकार्थः अंगाररूपार्थः तम अंगाररूपार्थं बोधं प्रति विशेषणीभूतः जातः, परतंत्रः जातः। अतः लक्ष्यस्थ अग्निशब्दादपि ढक् प्रत्ययः न भवितव्यः। तादृशी एव स्थितिः गोपयसोर्यत् इत्यत्र। गोपयसोर्यत् इत्यस्मिन् सूत्रे उच्चरितः यः गोशब्दः भवतु गव्यमिति लक्ष्य घटकस्य गोशब्दस्य बोधकः। लक्ष्यस्थस्य गोशब्दस्य बोधकत्वात् परतंत्रः। एवं सति गोपयसोर्यत् इति सूत्रे उच्चरितः यः गोशब्दः
तस्य परतंत्रत्वात् लक्ष्यस्थ गो शब्दस्य बोधकत्वात् न यत् प्रत्ययम् लभते अथवा तेन शब्देन न यत् प्रत्ययः भवति, परंच लक्ष्यस्थः यः गो शब्दः सोऽपि गो शब्दः लौकिकार्थं प्रति परतंत्रः। लौकिकार्थ आदिमान पिंडरूपः यः अर्थः लौकिकार्थः तं लौकिकार्थं प्रति सोऽपि गो शब्दः लक्ष्यस्थः अपि गो शब्दः परतंत्रः जातः। एवं सति परतंत्रत्वात् तेन शब्देन कथम यत् प्रत्ययः सः गो शब्दः कथम यत् प्रत्यय भाग भवति, कथम यत् प्रत्ययं लभते, संबंधं लभते इति प्रश्नः। अस्यैव प्रश्नस्य उत्तरं दातुं कथयति आचार्यः यद् सामान्यम् आश्रितं यत् उपमान उपमेययोः तस्य उपमानेषु धर्मो अन्यो व्यतिरिच्यते। उपमान उपमेययोः यत् यत् सामान्यम् आश्रितं। सामान्यः कश्चन उपमान उपमेययोर्मध्ये सामान्यः कश्चन धर्मः भवति। तो यत् यत् सामान्यम् आश्रितं तस्य तस्य उपमानेषु अन्यः धर्मः व्यतिरिच्यते, भिन्नः भवति। उपमानञ्च उपमेयञ्च तयोः उपमान उपमेययोः यथा ब्राह्मणवत् अधीते क्षत्रियः इत्यादौ। ब्राह्मणवत् अधीते क्षत्रियः, अत्र उपमानं ब्राह्मणः उपमेयश्च क्षत्रियः, उभयोर्मध्ये सामान्य धर्मः विद्यते अध्ययन कर्तृत्वम्। ब्राह्मणवत् अधीते क्षत्रियः इत्यादौ यथा ब्राह्मण क्षत्रिययोः मध्ये यत् समानः धर्मः स च समानः धर्मः कः अस्ति, अध्ययन कर्तृत्वम्। तच्च अध्ययन कर्तृत्वम् उपादीयते, अर्थात अध्ययन कर्तृत्व रूप सामान्य धर्मस्य अध्ययन कर्तृत्व रूप सामान्य धर्मम् आदाय एव उपमेयस्य क्षत्रियादेः सामान्य धर्मस्य सर्वस्य। उपमेयः यः क्षत्रियः तस्मिन् क्षत्रिये उपमानगतम् उपमाननिष्ठः यावन्तः अपि धर्माः ते समे धर्माः उपमेये न भवन्ति। एवं नास्ति यद् यावन्तः धर्माः तावन्तः समे धर्माः उपमेये अपि भवन्तु, एवं न भवति, एवं नास्ति। किंतु उपमान उपमेययोः मध्ये एकः एव कश्चन एवं भूतः धर्मः भवति, सामान्यः धर्मः यः उपमान उपमेययोः सामान्य रूपेण उभयत्र तिष्ठति। किंतु उपमेयातिरिक्तस्य उपमेयातिरिक्तेपि उपमाने कश्चन धर्मः भवति, अतिरिक्तः धर्मः भवति। उपमानातिरिक्ते उपमेयेपि अन्यः कश्चन अतिरिक्तः धर्मः भवति। समैः धर्मैः सादृश्यस्य आश्रयणं न भवति। एवं सति
उपमान उपमेयोर मध्ये यह सामान्य धर्मः तद सामान्य धर्मापेक्षया उपमेये कश्चन अतिरिक्तः उपमान उपमेयोर मध्ये भेदः अस्ति, अभेदः नास्ति। यदि समेऽपि धर्माः समानाः एव एके एव सन्ति उभयत्र तदा तु अभेदः भवितव्यः न तु भेदः, किन्तु उपमान उपमेयोर मध्ये भेदः वर्तते। अतएव तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वं, तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वं सादृश्यं भवति। तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वम् इति। भूयो धर्मवत्वम् अर्थात अधिके धर्माः भवन्ति, किन्तु समे धर्माः उपमाननिष्ठाः उपमाननिष्ठाः निखिलोऽपि धर्मः उपमेये न भवन्ति। कश्चन एव धर्मः, केचन एव धर्माः उपमान उपमेयोः एकनिष्ठाः भवन्ति। यथा ब्राह्मणवद अधीते क्षत्रियः इत्यत्र एकः एव धर्मः अध्ययनकर्तृत्वम्। अध्ययनकर्तृत्वरूपः यः सामान्य धर्मः सः सामान्य धर्मः उभयत्र विद्यते, उभयनिष्ठा इति। एवं इति इदमपि चिन्तनीयं वर्तते यद् कः धर्मः उपमाने यः उपमेये नास्ति उपमेयातिरिक्तः वर्तते। तत्र ब्राह्मणवदधीते क्षत्रियः इत्यत्र उपमेयातिरिक्तः उपमाननिष्ठः उपमेयातिरिक्तः उपमाननिष्ठः ब्राह्मणत्वरूपः यः धर्मः सः धर्मः अतिरिक्तः सः नास्ति उपमेये। उपमाननिष्ठः यः ब्राह्मणत्वधर्मः तदतिरिक्तः उपमेयनिष्ठः यः क्षत्रियत्वधर्मः क्षत्रियत्वरूपः धर्मः सः धर्मः अतिरिक्तः। अतः उपमानात् उपमेयः भिन्नः। मात्र ब्राह्मणत्व यथा उपमाननिष्ठः ब्राह्मणत्वधर्मः अतिरिक्तः तथा उपमेयनिष्ठः अपि क्षत्रियत्वधर्मः अतिरिक्तः। मात्र किमस्ति केन केन धर्मेण सादृश्यं वर्तते तो अध्ययन कर्तृत्वरूपेण धर्मेणैव अत्र सादृश्यं विद्यते। तद्वदेव सूत्रे यह अग्निशब्दः उच्चारितः तस्मिन् अग्निशब्दे अग्नित्वमस्ति। प्रयोगघटकः यः अग्निशब्दः तत्रापि अग्नित्वमस्ति। उभयत्र उच्चरितत्वरूपः धर्मः सामान्यः एकः। उच्चरितत्वरूपधर्मेण उभयोः सादृश्यं। सूत्रस्थः अग्निशब्दः लक्ष्यस्थः यः अग्निशब्दः उभयोः शब्दयोः या सूत्रस्थः यः अग्निशब्दः सः उपमानभूतः, लक्ष्यस्थः यः अग्निशब्दः सः उपमेयभूतः। उपमान उपमेययोः सामान्यः एकः धर्मः विद्यते उच्चरितत्वरूपः। अतः उच्चरितत्वरूप सामान्य धर्मस्य उभयोः तुल्यत्वेपि सूत्रस्थ लक्ष्यस्थ अग्निशब्दयोः तुल्यत्वेपि विधिसूत्रस्थः
यह अग्निशब्दः तत्र बोधकत्वं वर्तते या बोधकता वर्तते। प्रयोग घटकः यः अग्निशब्दः तत्र बोध्यत्वं वर्तते विद्यते। लक्ष्यस्थे अग्निशब्दे बोध्यत्वेन विशेषता विद्यते इति अस्ति धर्मभेदः। एवं सति समे धर्माः नैव तुल्याः। अतः सूत्र लक्ष्यस्थः यः अग्निशब्दः सः अग्निशब्दः कार्यान्तरस्य बोधकत्वेपि अर्थान्तरस्य लौकिकार्थस्य बोधकत्वेपि परतन्त्रः न भवतीति। तात्पर्यमिदमस्ति यद् दृष्टांत दाष्ट्रांतिक अर्थात उपमान उपमेय भाव सिद्ध्यर्थम अवश्यमेव कश्चन समानः धर्मः आश्रियते, कश्चन तुल्यस्य धर्मस्य आश्रयणम् अवश्यमेव कर्तव्यम्। किन्तु उपमान उपमेयोः मध्ये सर्वथा भेदः न भवति, किन्तु तयोः सर्वो व्यवहारः अभिन्नः एव भवेत् एवं नास्ति। केनचित् धर्म कारणेन अभेदत्व व्यवहारः अन्यत्र भेदत्व व्यवहारः एव। एवं सति विधिसूत्रस्थात् अग्निशब्दात् प्रयोगस्थः यः अग्निशब्दः तस्यापि कार्यान्वयापत्तिः भवितव्यः इति न शङ्कनीया। सर्वांशे अभेदे कदापि उपमानुपमेय भावः न भवितुम् अर्हति। एवं सति यथा ब्राह्मणवत् अधीते क्षत्रियः इत्यादौ ब्राह्मण क्षत्रिययोः भेदे सत्येव अध्ययन क्रिया साम्यमाश्रित्य तयोः उपमान उपमेय भावः कल्प्यते। तथैव अथ च उपमेये क्षत्रिये व्यवदिश्यमानम् अध्ययनम् उपमाने ब्राह्मणेपि निश्चप्रचमेव समन्वीयते। यदि ब्राह्मणाध्ययनेन तुल्यं क्षत्रियाध्ययनमुच्यते इति ब्राह्मणाध्ययनेन तुल्यं अध्येतृभेदेन भिन्नयोरेव अध्ययनयोः सम्यक् ज्ञानपूर्वक सम्यक् उच्चारणादिकं सौष्ठवं कमपि व्यतिरिक्तं साधारणं धर्माश्रित्य उपमान उपमेय भावः कल्प्यते। एतेन किम् आगच्छति यद् उपमान उपमेय भावः सर्वथा भेदे एव भवति, उपमान उपमेय भावः अभेदे न भवति। उपमान उपमेयोः वास्तविक रूपेण उभयत्र भेदे सत्येव उभय साधारणं कमपि एकं धर्ममाश्रित्य तयोः कल्पितेपि अभेदे सादृश्यं व्यवह्रियते, सादृश्यम् उपचर्यते। यथा पुनः पुनः वच्मि ब्राह्मण क्षत्रिययोः अध्ययन कृतं यत् सादृश्यं क्वचित् अभेदेपि अत्र तु भेदः स्पष्टः। ब्राह्मणवत् अधीते क्षत्रियः इत्यत्र उपमान उपमेयोः क्वचित्
अभेदेपि कल्पितं भेदम उपचर्य, कल्पितं भेदम आश्रित्य, भेदेपि काल्पनिकं भेदमादाय, व्याकरणे अभेदेपि काल्पनिकं भेदम आदाय एव सादृश्य व्यपदेशः यथा विधिसूत्रस्थ प्रयोगस्थयोः अग्निशब्दयोः अभिन्नानुपूर्विकत्वेन एकः सूत्रस्थ विधिसूत्रस्थ प्रयोगस्थयोः अग्निशब्दयोः अभिन्नानुपूर्विकत्वेन समानः अभिन्नानुपूर्विकत्वेन एकः भेदः नास्ति, तथापि प्रयोग सूत्र प्रयोग रूप स्थान भेदेन अधिकरण भेदेन, सूत्र प्रयोग रूप स्थान भेदेन अधिकरण भेदेन वा शब्द व्यपदेश परत्वेन शब्द परत्वार्थ परत्व उपाधि भेदमाश्रित्य एकः शब्द परः एकः अर्थ परः इति उपाधिमाश्रित्य प्रकारता समानाधिकरणत्व विशेषता समानाधिकरणत्व रूप धर्म भेदे सति तयोः उच्चारण परतंत्रत्वम् अर्थ परत्वं वा कमपि साधारणं धर्ममाश्रित्य सादृश्य व्यपदेशः कर्तव्यः। तात्पर्यमिदमस्ति प्रकारता समानाधिकरणत्व विशेषता समानाधिकरणत्व। सूत्रस्थः यः अग्निशब्दः विद्यते सः प्रकारः, लक्ष्यस्थः यः अग्निशब्दः विद्यते सः विशेष्यः। अतः तत्र विशेष्यता समानाधिकरणता, सूत्रस्थे अग्निशब्दे प्रकारता समानाधिकरणता, अयमपि एकः धर्मः। एवं सति बहवः धर्माः अनेके धर्माः सन्ति। येन धर्मेण सूत्रस्थ लक्ष्यस्थ अग्निशब्दयोः भेदः। अनेके धर्माः सन्ति येन धर्मेण उभयोः भेदः मात्र अग्नित्वरूपः शब्दः एकः। अत्र अद्य कारिकाद्वयस्य व्याख्यानं समाप्तम्। अहम् अद्यैव अत्र विरमामि। भवतां समेषां कृते धन्यवादाः। अद्य अत्र वृष्टिः भवति। यस्मिन् नगरे अहम् अस्मि वृष्टिः इदानीं प्रचलति। मध्ये विद्युतः अपि गमिष्यति इति, किन्तु व्याख्यानमपि जातम्। पुनः अहं भगवत्कृपया आगामि सप्ताहे उपस्थितो भविष्यामि भवतां समेषां श्रावयितुं। तावत् कृते भवतां धन्यवादाः। नमो नमः।